गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पद आनशृण्वन्नोतिभिः सीदसादनम् ॐ श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु श्रीमहासरस्वत्यै नमः। गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। श्रीगुरुभ्यो नमः। हरिः ओम्। ॐ नमो भगवते रुद्राय। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ॐ शान्तिः शान्तिः शान्तिः। ईशावास्यमिदगुं सर्वै यत्किञ्च जगत्यां जगतु तेन त्यक्तेन भुञ्जीधामा कृतः कस्य स्विद्दनम् कुर्वन्नेवेह कर्माणि जिजीविषेच्छतगुं समाः। एवं त्वयि नान्यदेतोऽस्ति न कर्म लिप्यते नरे असुर्यानामते लोका अन्धेन तमसा वृताः तागुंस्ते प्रेत्याभिगच्छन्ति ये केचात्महनो जनाः। अनेजदेकं मनसो जवीयो नैनद्देवा आप्नुवन् पूर्वमर्षत् तद्धावतोऽन्यानत्येति तिष्ठत्तस्मिन्नपो मातरिस्वा दधाति तदेजति तन्नैजति तद्दूरे तद्वन्तिके तदन्तरस्य सर्वस्य तदु सर्वस्यास्य बाह्यतः यस्तु सर्वाणि भूतान्यात्मन्येवानुपश्यति सर्वभूतेषु चात्मानं ततो न विजुगुप्सते। यस्मिन् सर्वाणि भूतान्यात्मैवाभूद्विजानतः तत्र को मोहः कः शोक एकत्वमनुपश्यतः। सपर्यगाचुक्रमकायौरनमस्नाविरगुं शुद्धमपापविद्धम् कविर्मनीषी परिभो स्वयंभूर्यादा तद्यतोर्दान् व्यवधाश्चास्वतेभ्यः समाभ्यः अन्तन्तमप्रविशन्ति ये विद्यामुपासते ततो भूय युवते तमो य उविद्यया गुम्रताः अन्यदेवाहुर्विद्ययान्यदा आहुरविद्यया इति शुश्रमधीरा नायेनस्तद्विचक्षिरे विद्याञ्च यस्तद्वेदो भयगुंसः अविद्यया मृत्युन्ते द्वाविद्ययामृतमश्नुते अन्तन्तमप्रविशन्ति ये सम्भूतिमुपासते ततो भूय युवते तमो यवुसम्भूत्यागुम्रताः अन्यदेवाहुः सम्भवादन्यदा आहुरसम्भवातु इति शुश्रमधीरा नायेनस्तद्विचक्षिरे सम्भूतिञ्च विनाशञ्च यस्तद्वेदो भयगुंसः विनाशेन मृत्युन्ते द्वा सम्भूत्यामृतमश्नुते हिरण्मयेन पात्रेण सत्यस्यापि हितं मुखम् तत्त्वं पूषन्नपावृणु सत्यधर्माय दृष्टये
पूषन्नेकऋषेयमसूर्यप्राजापत्यौ यूहरस्मिन् समूहतेजो यत्ते रूपं कल्याणतमन्तत्ते पश्यामि योऽसावसौ पुरुषः सोऽहमस्मि वायुरनिलममृतमदेदं भस्मान्तगुं शरीरम् ॐ क्रतो स्मर कृतगुं स्मर क्रतो स्मर कृतगुं स्मर अग्नेन यसुपदाराये अस्मान् विश्वानि देववयुनानि विद्वान् योऽद्यस्मज्जुहुरानमेनो भूयिष्ठान्ते नमभुक्तिं विधेम ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्तिः शान्तिः शान्तिः।